गुणी गुणं वेत्ति न वेत्ति निर्गुणो बली बलं वेत्ति न वेत्ति निर्बलः पिको वसन्तस्य गुणं न वायसः करी च सिंहस्य बलं न मूषकः एवं हि संस्कृत भाषा गुणान् जानन्तः तत्र भवन्तः संस्कृताभिमानिनः दर्शकाः उपस्थिता अस्ति पुनरेकदा वार्तावली भवतां मनोरञ्जनाय ज्ञानवर्धनाय च अभिनन्दामि अहं सत्यप्रिया सुमधुरे संस्कृत सौरभं दिग्दिगंतरेषु दर्शकान् प्रति आवहेद् एषा वार्तावली इत्येव कामनापूर्वकम् अहं गवीश द्विवेदी अपि अभिवादये अद्यतनं सुभाषितमपि आत्मविश्वासस्य नूतन प्रकाशम् आनयति प्राप्तव्यमर्थं लभते मनुष्यो देवोऽपि तं लङ्घयितुं न शक्तः तस्मान्न शोचामि न विस्मयो मे यदस्मदीयं न हि तत्परेषाम् मनुष्य को जो प्राप्त होना होता है उसका उल्लंघन करने में ईश्वर भी समर्थ नहीं होते, इसलिए मुझे न आश्चर्य है और न ही शोक, क्योंकि जो मेरा है वह कोई और मुझसे छीन नहीं सकता। Whatever belongs to you will come to you. Even God cannot change that. That is why I do not get either disappointed or surprised. No one else can take whatever is mine. यथा सुभाषितानि भाषायाः जीवनस्य च प्रवाहं धारयन्ति तथा एव अस्माकं कार्यक्रमस्य प्रवाहः वसति प्रवाही वार्तासु अधुना कार्यक्रमः एषः प्रवाहपरः भवेत् एतदर्थं प्रस्तूयन्ते प्रवाही वार्ताः देशस्य पञ्चदश राष्ट्रपतिः अभवत् द्रौपदी मुर्मुः मुख्य न्यायाधीशः एनवी रमणः तस्यै शपथम् अग्राहयत् द्रौपदी मुर्मुः तावत् देशस्य आद्या आदिवासिनी महिला राष्ट्रपतिः प्रधानमंत्री नरेंद्र मोदी शुक्रवासरे संयुक्त राष्ट्रस्य महासचिवेन एंटोनियो गुटेरेस इत्येतेन सह दूरभाषेण आलपितवान् उभौ अपि कांगो प्रकरणे चर्चां कृतवन्तौ अत्र सद्यः संजाताक्रमणे द्वौ भारतीय शान्तिदूतौ हुतात्मतां गतौ प्रधानमंत्री नरेंद्र मोदी गांधीनगरे अंतरराष्ट्रीय वित्तीय सेवा केंद्र प्राधिकरणस्य मुख्यालय भवनस्य आधारशिलां स्थापितवान् असौ भारतस्य इंटरनेशनल बुलियन एक्सचेंज इत्येतदपि प्रावर्तयत् पश्चिम बंगाल प्रशासने मंत्री पदशोभितस्य पार्थ चटर्जी इत्येतस्य प्रवर्तन निदेशालय द्वारा निगडनान्ते तत्समीपवर्ती सहयोगिन्याः अर्पिता मुखर्जी इत्येतस्याः भवनात् 50 कोट्यधिक रूप्यकाणि आभूषणानि स्वर्णपत्राणि चाधिगतानि निदेशालयेन उभौ अपि निगडितौ पार्थ चटर्जी विद्यालयस्य नियुक्ति भ्रष्टाचारेण अपि आरोपितः शत्रुंजय क्रीडायाः बृहत्तम प्रदर्शनस्य चेस ओलंपियाड इत्येतस्य शुभारम्भः चेन्नई स्थिते महाबलिपुरे अभवत् प्रधानमंत्री नरेंद्र मोदी एतत् प्रतियोगितायाः शुभारम्भं कृतवान् ऐदं प्राथम्येन इयं ओलंपियाड क्रीडा भारते आयोज्यते सहैव अत्र अनेके क्रीडकाः प्रतिभागं गृह्णन्ति 88+100 क्रीडकाः मुक्तवर्गे अथापि महिलावर्गे 62+100 महिला क्रीडकाः क्रीडिष्यन्ति द्वाविंशानां राष्ट्रमंडल खेलानां बर्मिंघमे शुभारम्भः उद्घाटन समारोह सत्रे भारतीय दलस्य नेतृत्वं बैडमिंटन क्रीडिका पीवी सिंधुः पुरुषवर्गीयः हॉकी क्रीडा नायकः मनप्रीत सिंहश्च कृतवान् राष्ट्रमंडल क्रीडायां एतस्मिन् वर्षे भारतस्य 200+ क्रीडकाः भागं गृह्णन्ति रत्नमेव एतादृशी एका नायिका देशस्य उच्चतमस्य पदस्य गौरवं वर्धयन्ती प्रमाणितवती यत् यदा गुणैः सह दृढनिश्चयः अपि स्यात् तर्हि पंक्तौ स्थितः अन्तिमः जनः अपि शिखरम् अधिविलसति आम् अद्य वार्तावल्यां विशेषे वृत्ते वयं प्रस्तुमः ईदृशम् एव व्यक्तित्वं यद्द्वारा स्वीये जीवने अनेके संघर्षाः सम्मुखीकृताः यद्द्वारा च देशस्य सुदूरस्थ प्रभागे आदिवासी समुदाये जनन् लब्ध्वा अपि देशस्य सर्वोच्च पदम् अलंक्रियते सम्प्रति आयान्तु अवलोकयामः वयम् एतेन वृत्तमाध्यमेन राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः संघर्षयुतां सहृदयतापूर्णां प्रेरणास्पदजीवनगाथाम्
द्रौपदी मुर्मू। ईश्वर की शपथ लेता हूँ कि ईश्वर की शपथ लेती हूँ कि मैं श्रद्धापूर्वक भारत के राष्ट्रपति के पद का कार्यपालन करूंगी भारत के राष्ट्रपति पद का कार्यपालन करूंगी। ऐषमः जुलाई मासिकः पञ्चविंशः दिनाङ्कः भारताय तदा ऐतिहासिकः सिद्धः यदा द्रौपदी मुर्मू महोदया भारतस्य प्रथमादिवासी महिला रूपेण राष्ट्रपति पदव्ययी शपथं गृहीतवती। एतेन सहैव निखिलेपि देशे उत्साह लहरी प्रसृता। विशेषतः द्रौपदी मुर्मू वर्यायाः पैतृके ग्रामे ओडिशा राज्यस्य रायिरङ्गपुरे राष्ट्रपति रूपेण स्वीये आद्ये एव संबोधने तया राष्ट्रपति पदं यावत् स्वसंप्राप्त्यवसरः देशस्य निर्धनानां महिलानां प्रवंचितानां च जनानां विजयः इति प्रतिपादितम्। ये हमारे लोकतंत्र की ही शक्ति है कि उसमें एक गरीब घर के पैदा होने बेटी दूर सुदूर आदिवासी क्षेत्र में पैदा हुई बेटी भारत के सर्वोच्च संवैधानिक पद तक पहुंच सकती है। राष्ट्रपति के पद पहुंचना मेरी व्यक्तिगत उपलब्धि नहीं है, ये भारत की प्रत्येक गरीब की उपलब्धि है। हमारा निर्वाचन इस बात का सबूत है कि भारत में गरीब सपने भी देख सकता है और उन्हें पूरा भी कर सकता है। राष्ट्रपति भवने ही विशेष समारोहे राष्ट्रपति पदासीनायाः द्रौपदी महोदयायाः भव्यतया स्वागतं जातम्। राष्ट्रपति भवन प्रांगणे सेनात्रयस्य संयुक्त वाहिनी द्वारा नवनिर्वाचितां राष्ट्रपति पदासीनतांगतां द्रौपदी मुर्मू वर्याम उद्दिश्य विशेषाभिवादन प्रक्रिया सोत्साहं सादरं च प्रपूरिता। एतेन सममेव भारतस्य इतिहासे अभिनवाध्यायः आरब्धः। देशस्य सर्वोच्चपदे सर्वसाधारण जनजातिवर्गीयायाः सुपुत्र्याः शिखरारोहणस्य। वार्तावली वृत्तम् डीडी न्यूज। गौरवास्पदम् एतद् यद् भारतस्य संविधानं सर्वेभ्यः समानावसरान् प्रददाति तथा च एतदपि अस्मत् संस्कृत्याः एव महात्म्यं यत् देशे अस्मिन् प्रत्येकं पुष्पं प्रफुल्लम् अवसरं प्राप्नोति। अत्र तु संस्कृतिसाधकाः भाषाविदः अपि पूर्वाग्रहेण विना सनातनसंस्कृत्याः गौरवगीतानि गायन्ति। एतादृश एव संस्कृतप्रेमी भाषाविद् वेदाध्याता हयातुल्लाह चतुर्वेदी वर्यः विराजते अत्र वार्तावल्याः त्रिज्या प्रभागे संवादाय। संकेत पढ़ना बहुत ही आसान है। संस्कृत का नाम है सम्यक पारिभाषिका और शुद्धाकृता या भाषा सा संस्कृत जो व्याकरण से ग्रामर से बांध कर साफ कर दी गई है, इसी का नाम तो संस्कृत है। वंश श्रेण्याः अन्तरालस्य सर्वाः श्रृङ्खलाः परिच्छिद्य अस्माकं समक्षं प्रस्तुवन्ति ये संस्कृत प्रेम्णः अद्भुतम् उदाहरणम्। तेषु एव जनेषु एकतमः राजते हयातुल्ला चतुर्वेदी वर्यः, येन मुस्लिम परिवारे लब्धं जन्म, येन अध्यापितं आरम्भतः एव संस्कृतं, नाम विशेषतः तु येन 80 वर्ष देशीयेन अद्यापि बालकाः निशुल्कं संस्कृतं पाठ्यन्ते। सर्वेभ्यः प्रेरणास्वरूपः च पण्डितवर्यः, यः मदरसा शिक्षणसंस्थानेषु अपि संस्कृतपाठनाय प्रयासं करोति, स एव अद्य वार्तावल्याम् अस्मत् समक्षं विराजते संवादार्थम्।
पंडित चतुर्वेदी चेति उपाधिभ्याम अलंकृतेन पंडित हयातुल्ला चतुर्वेदी वर्येण समलंक्रियते अद्यतनः त्रिज्या प्रभागः। महोदय, वार्तावली परिवार पक्षतः अहम् स्वनमनम् समर्पयामि। नमो नमः। संस्कृतं प्रति भवतः उत्कृष्ट रुचि कारणात् भवान् पंडित चतुर्वेदी चेति उपाधिभ्याम अलंकृतः अस्ति। कथं भवतः रुचिः संस्कृत ग्रंथेषु उत्पन्ना इति वयं ज्ञातुकामाः। संस्कृत भाषां पठितुं कक्षायां प्रारम्भः, मगर प्रथम स्थाने उपस्थिता, तो मम संस्कृत ज्ञानात् प्रभाविता जना चतुर्वेदी द्विवेदी उद्भी कथम कथयन्ति न एवम् अर्थ। मैं जात्या न चतुर्वेदी अस्मि न पंडितानां बच्चे उत्पन्ना, अहम तु जन्मजात मुस्लिम परिवारे उत्पन्ना, किन्तु संस्कृत भाषाया जाने एव जना कथयन्ति चतुर्वेदी द्विवेदी, मगर संस्कृत भाषायां रुचि आराधनं भवति सम्मानं भवति। मम पुत्रवधूः पुत्रौ संस्कृत भाषायां बीए कृता, प्रथम स्थाने पूरा, सर्वे परिवार संस्कृत भाषायां उत्पन्ना, संस्कृत भाषा ज्ञानम् अरबी भाषा ज्ञानम्। 3,000 वर्ष पर्यन्तं भवान् शिक्षण कार्ये अपि संलग्नः आसीत्। आधुनिक संस्कृत शिक्षणे अन्ये के प्रयासाः कर्तुं शक्यन्ते, कृपया शिक्षक दृष्ट्या अस्मान् बोधयतु। संस्कृत भाषायां शिक्षणम् अत्यावश्यकं वर्तते, मदरसायाम् अपि संस्कृत भाषायां पाठयितुम् उद्यतो अस्मि, जनानां समक्षम संस्कृत भाषायां संगोष्ठ्यां सेवा कर्तुं समर्थो अस्ति। संस्कृत भाषायां महत्त्वं अवश्यमेव जानीयात्। बिना संस्कृत भाषायां ज्ञानेन मैत्रीयं धारणे वर्तते, राष्ट्रीय एकतायै अखण्डतायै संस्कृत भाषायां ज्ञानम् अति महत्वपूर्णम् अस्ति। कक्षायां पुस्तकान् पठन। और आइए अब सीधे चंडीगढ़ का रुख करते हैं। आपको बता दें कि गृह मंत्री अमित शाह आज यहां पर